स्वरूपानुसन्धानाष्टकम्। तपोयज्ञदानाभिशुद्धबुद्धिः विरक्तो नृपादेः पदे तुच्छबुद्ध्या परित्यज्य सर्वं यदा आप्नोति तत्त्वं परं ब्रह्म नित्यं तत्येव अहम् अस्मि। दयालुं गुरुं ब्रह्मनिष्ठं प्रशान्तं समाराध्य भक्त्या विचार्य स्वरूपं यदाप्नोति तत्त्वं निधिध्यास्य विद्वान् परं ब्रह्म नित्यं तत्येव अहम् अस्मि। यदानन्दरूपं प्रकाशस्वरूपं निरस्तसप्रपञ्चं परिच्छेदहीनम् अहं ब्रह्मवृत्ति एकगम्यं तुरीयं पदं ब्रह्म नित्यं तत्येव अहम् अस्मि। यत् अज्ञानतो भाति विश्वं समस्तं विनष्टं च सद्यो यत् आत्मप्रबोधे मनोवागतीतं विशुद्धं विमुक्तं परं ब्रह्म नित्यं तत्येव अहम् अस्मि। निषेधे कृते नेति नेतीति वाक्यैः समाधिस्थितानां यदा भाति पूर्णम् अवस्थात्रयातीतं एकं तुरीयं परं ब्रह्म नित्यं तत्येव अहम् अस्मि। यदानन्दलेशैः समानन्दि विश्वं यदा भाति सत्त्वे तत् अभाति सर्वं यदा लोकने रूपम् अन्यत् समस्तं परं ब्रह्म नित्यं तत्येव अहम् अस्मि। अनन्तं विभुं सर्वयोनिं निरीहं शिवं सङ्गहीनं यत् ओङ्कारगम्यं निराकारम् अतिउज्ज्वलं मृत्युहीनं परं ब्रह्म नित्यं तत्येव अहम् अस्मि। यदानन्दसिन्धौ निमग्नः पुमान् स्याद् अविद्याविलासः समस्तप्रपञ्चः तदा न स्फुरति अद्भुतं यत् निमित्तं परं ब्रह्म नित्यं तत्येव अहम् अस्मि। इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमत्शङ्करभगवतः कृतौ स्वरूपानुसन्धानाष्टकम्। हरिः ओम्।